ईश्वरा परमा कृष्णा सच्चिदानन्दविग्रहा अनादिर्गोविन्दा सर्वकारणकारणम् पवित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनाय सम्भवामि युगे युगे भोक्तारां यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां मृच्छति सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृत् वेदविदेव चाहम् ममैवंशो जीवलोके जीवभूतसनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्नानि कर्षति त्वेषामेवानुकम्पार्ता अहमज्ञजं तमः नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वतः त्वेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते मच्चिता मद्गतप्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च अहं सर्वस्य प्रभो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्वितः देहिनोऽस्मिन् यदा देहे कौमारं यौवनं जरा तदा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति मात्रास्पर्शस्तु कौन्तेय स्थितोष्णसुखदुःखः आगमापायिनो नित्यास्त्वान्तितीक्षस्व भारत न जायते म्रियते वा कदाचिन्न्यायं भूत्वा भवितवा न भूयः अजो नित्याशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे मया तद्मिदं सर्वं जगदव्यक्तमूर्तिनां मत्सानि सर्वभूतानि न चाहं देशवस्थितः